सर्वलोकनिवासिन्ये नमः संसारदुःखशमन्ये नमः सर्वयागफलप्रदाय नमः सकलाय नमः सत्यसङ्कल्पाय नमः सत्याय नमः सत्यप्रदायिन्ये नमः संतोषजनन्ये नमः साराय नमः सत्यलोकनिवासिन्ये नमः समुद्रयततनयाराध्याय नमः सामगानप्रियाय नमः सद्गुणाय नमः सकलेष्टदाय नमः सत्यलोकनिवासिन्ये नमः समस्तसुरसेविताय नमः सर्वसम्पदजनन्ये नमः सद्गुणाय नमः सकलेष्टदाय नमः सनकासौख्यप्रदायिन्ये नमः साध्याय नमः सिद्ध्यै नमः सदाशिवाय नमः ओं सर्वशास्त्रात्मगोचराय नमः ओं सर्वज्ञाय नमः सर्वतोमुखे नमः समयाय नमः समयाचाराय नमः ओं सत्यशग्रन्थभेदिन्ये नमः सप्तकोटिमहामन्त्रमात्रे नमः सर्वप्रदायिन्ये नमः सुगुणाय नमः ओं सर्वोपाधिर्मुक्त्यै नमः सत्यज्ञानप्रदायिन्ये नमः विकाररूपाय नमः विपस्ये नमः विप्राराधनतत्पराय नमः विप्रकल्याण्ये नमः विप्रवाक्यस्वरूपिण्ये नमः विप्रमन्दिरमध्यस्थाय नमः विप्रवादिविनोदिन्ये नमः विप्रोवादिनिर्भक्त्यै नमः विप्रहय्य विमोचन्ये नमः विप्रत्रात्र्ये नमः विप्रगोत्राय नमः विप्रगोत्र विष्णुरूपाय नमः विनोदिन्ये नमः विष्णुमायाय नमः विष्णुमत्याय नमः विष्णुगर्भाय नमः विचित्र्ये नमः वैष्णव्ये नमः विष्णुभगन्ये नमः विज्ञानखलरूपिण्ये नमः विज्ञानसङ्कल्पाय नमः ओं विष्णुसङ्कल्पाय नमः विश्वामित्रप्रसादिन्ये नमः विभुदाय नमः विदारज्ञाय नमः वेदतत्त्वार्थरूपिण्ये नमः विरूपाक्षे नमः विरोधाय नमः विभवाय नमः विद्याय नमः विश्वस्ताय नमः विबुधोज्ज्वलाय नमः वीरभद्राय नमः वरारोहाय नमः वरारोगे नमः रौद्रङ्गारूढाय नमः ओं तुलाधारफलप्रदाय नमः तुलामाघस्नानपुष्टाय नमः तुष्टिपुष्टिप्रदायिन्ये नमः तुरङ्गम प्रसन्तुष्टाय नमो नमः तुलिताय नमः तुल्यमध्यकाय नमः तुलोत्तुङ्गाय नमः तुष्टाय नमः तुष्टिजनन्ये नमः तुष्टिलोकनिवासिन्ये नमः तुलामध्याय नमः तुलस्थाय नमः तुल्यरूपिण्ये नमः तुर्यगुणगम्भीराय नमः तुर्यानाथस्वरूपिण्ये नमः तुर्याविद्यानन्दसन्तुष्टाय नमः तुर्यशास्त्रार्थादिन्ये नमः तुर्यशास्त्रविदत्वज्ञाय नमः तुर्याभावविनादिन्ये नमः निलयाश्रमवास्ताय नमः वनदुर्गाय नमः वनालयाय नमः वनजाक्षे नमः वनचर्ये नमः वक्षुदाय नमः विसमोहिन्ये नमः वसिष्ठवामदेवादिवन्द्याय नमः वन्द्यास्वरूपिण्ये नमः वेद्याय नमः वैद्याय नमः ओं वैद्यचिकित्साय नमः वसुन्धराय नमः वशुद्गाराय नमः ओं वसुत्राताय नमः वसुमात्रे नमः ओं वसुजन्म विमोचन्ये नमः वसुप्रदाय नमः वामदेव मनोहराय नमः वागेश्वर्ये नमः वाङ्मनस्ताय नमः स्वसिजे नमः वनवासभुवे नमः वायुदेव्ये नमः वरारोहाय नमः ह्रीं कुलोद्भवाय नमः हितप्रदाय प्रज्ञाय नमः हितप्रदाय नमः हितकाराय नमः हितप्रदाय नमः हितगर्भप्रदाय नमः हेमवज्ये नमः हेमा हेमचन्द्रवासिने नमः हेमगजाय नमः हितकर्मप्रदायिने धिकारुण धिषमाय नमः धर्मफलप्रदाय नमः धर्मरूपाय नमः धर्माचार्य नमः धर्माचाराय नमः धर्मनिवासिने नमः धर्मविद्या धर्मवेदाय नमः धूर्तनिवासिन्ये नमः धूर्तविनाशिन्ये नमः धनधान्याय नमः धीररूपाय नमः नमः योगेश्वर्ये नमः योगमाया विलासिन्ये नमः योगिन्ये योगार्थाय नमः योगाय नमः योगविग्रहाय नमः योगहस्ताय नमः योगभोगे नमः योगमाजुपदे योगारूपाय नमः योगजयाय नमः योध्रे नमः योगसुत्पराय योधासुत्पत्यो योगसुतत्पराय नमः योगिन्ये नमः योगिनीशिवाय नमः योगज्ञानप्रदायिन्ये नमः योगेश्वरनाथाय नमः योगेश्वरहृदयस्थाय नमः हृदयस्थाय नमः योगाय नमः योगक्षेमे नमः योगक्षेम विधायिन्ये योगराजेश्वराध्याय नमः योगानन्दस्वरूपिण्ये नमः सकारूपाय नमः पुष्पाय प्रतीचे प्रबोधप्रियाय नमः प्राचीनाय नमः प्राणचित्राय नमः सुप्रभाय नमः संतुष्टाय नमः प्राणाय परायणाय नमः प्राज्ञाय प्रायज्ञाय नमः प्रणवाय नमः प्राणाय नमः प्रवृत्त्याय नमः प्रकृत्याय नमः पराय नमः प्रबन्धाय प्रबन्धाय नमः परमाय नमः प्रज्ञाय नमः प्रारब्धनाशिन्ये नमः ओं प्रबोधनिरताय नमः प्रेक्षाय नमः प्रबन्धाय नमः प्राणसाक्षिणे नमः प्रयागत्यन्तनिलयाय नमः अध्यन्तनिलयाय नमः प्रणवा प्रजेश्वर्ये नमः जोगारूपाय नमः जोगक्षेमे नमः चमत्कृत्ये नमः चक्रवर्ती कुलाधाराय नमः चक्रधारिण्ये नमः चित्तगेयाय नमः चिदानन्दाय नमः चित्रूपाय नमः चित्तुल्लासायन्ये नमः चित्तप्रसमन्ये नमः चिदात्मदाय शान्ते नमः चम्पकाय नमः द्राविड्ये नमः दयाय नमः दामोदर्ये नमः दया दामोदर समहोदर्ये नमः द्राव्ये दात्र्ये नमः
दान प्रियाय नमः दाम्ये नमः दानश्रिये नमः दिव्या द्विजाय नमः दन्तिकाय नमः दन्तिन्याय नमः दन्तपङ्क्तिविराजिताय नमः दर्पणाय स्वच्छाय नमः ध्रुवपटलवासिन्यः दशावतारजनन्यः देशदिग्ने दशदिशाय नमः दशदस्यै नमः दयानिध्यं देशकालयुषोधिन्ये మన కోతిబొమ్మ సెంటర్లో వేయించేసినటువంటి లక్ష్మీ సాయి మందిరమునందు ఈ సంవత్సరం శ్రీదేవి శరన్నవరాత్ర మహోత్సవ సహిత శ్రీ సాయినాథ స్వామి వారి పుణ్యతిథి మహోత్సవాలు చేయటానికి ఇక్కడ భక్తులందరి సహకారంతో అమ్మవారిని బాబావారిని ఇద్దరిని కూడా ఏర్పాటు చేసుకున్నాం. ఈరోజు అమ్మవారి అవతారం వేదమాత గాయత్రి. ఈ రోజున ఉదయం నుంచి కూడా భక్తులందరి సహకారంతో గణపతి పూజ, ఆ పుణ్యాహవాచన, రక్షాబంధన ధారణ, అనంతరం అమ్మవారి సహస్రనామ కుంకుమార్చన, శ్రీ ఉమాపార్థివేశ్వర స్వామి వారికి ఏకవార రుద్రాభిషేక కార్యక్రమం, సాయంకాలం అష్టోత్తర శతకమల హోమము మరియు చతుర్వేద స్వస్తి నీరాజన మంత్రపుష్పాలు, దర్బారు సేవ ఇత్యాది కార్యక్రమాలతో ఉండాలని, మనకుండేటువంటి అతివృష్టి అనావృష్టి బాధల నుంచి భక్తులందరినీ కూడా ఆ యొక్క లోకమాత వేదమాత గాయత్రి కాపాడి రక్షించాలని మనస్ఫూర్తిగా కోరుకుంటూ స్వస్తి.